प्रातः स्मरामि गणनाथं नाथबन्धुं सिन्दूरपुरपर शोभितगण्डयुग्मम् उदण्डविघ्न परखण्डन चण्डदण्ड माखण्डलादिसुरनायक वृन्दवन्द्यम् प्रातः स्मरामि भवभीतिमहार्तिनाशम् नारायणं गरुडवाहनमव्यनाभम् ग्राहविभूतवर वारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं ऋषभवाहनमम्बिकेशं खड्वाङ्गशूल वरदाभयहस्तमीशं संसाररोगहरमौषधं द्वितीयम् प्रातः स्मरामि शरदेन्दुकरोज्ज्वलाभां सदरत्नमकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डल मृचोऽथ तनुरेजुंसि सामान्यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकं लक्ष्यं चिन्तरूपं ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनि राहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम् भृगुर्वसिष्ठः क्रतुरङ्गिराश्च मनुः पुलश्च पुलहश्च गौतमः रघो मरीचिस्य च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम् सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलौ च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम् सप्तार्णवा सप्तकुलाश्चलाश्च सप्तर्षयद्विपवनानि सप्तः भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम् पृथिवी सगन्धा सरसास्तथापः स्पर्शी च वायुर्ज्वलितं च तेजः नभः सशब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातम् इत्थं प्रभाते परमं पवित्रं पठेदस्मृद्वासुर्या च भक्त्या तुः स्वप्ननाशस्तुहं सुप्रभातं भवेच्च नित्यं भगवत्प्रसादात्।